प्रधानमंत्री नरेंद्र मोदी अद्य गुजरातनगरे 440 विकासयोजनाः नागरिकेभ्यः उपायनीकरिष्यति। आवासयोजनान्तर्गतानां गृहाणां कुञ्जिकाः 19,000 लाभार्थिभ्यः समर्पयिष्यति असौ। गांधीनगरे गिफ्ट सिटी इत्यस्य परियोजनानाम् अपि सः समीक्षां करिष्यति। मोखा इत्येतत् भीषण चक्रवात स्वरूपं धत्ते। बांग्लादेश म्यांमार तटवर्ती क्षेत्राणि यावत् प्रवर्धते चक्रवातः एषः। श्वः प्रातः यावत् चक्रवातः एषः स्वीये साकल्यस्वरूपे स्यात् इति सञ्चेतना। अद्य एतस्मात् कारणात् तावत् अंडमान निकोबार द्वीपसमूहे अतिवृष्टेः अपि आधिक्यस्य अनुमानम्। पश्चिमबंगाले तमिलनाडुराज्ये च द केरल स्टोरी इत्याख्ये चलचित्रे प्रतिबन्धविरुद्धम् अद्य उच्चतमन्यायालये प्रथमं वादश्रवणं स्यात्। चलचित्रनिर्माता स्वयं तत्रत्य प्रतिबन्धविरुद्धं स्वयाचिकां प्रस्तुतवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः बांग्लादेशस्य प्रधानमन्त्रिपदासीनया शेख हसीना इत्येतया समं मेलनं कृत्वा विभिन्नेषु क्षेत्रेषु द्विपक्षीय सहयोगम् अथ पारस्परिकहितप्रकरणम् अवलम्ब्य चर्चां कृतवान्। अद्य हिंद महासागर सम्मेलने प्रतिभागं कुर्यात् जयशंकरः। पाकिस्तानस्य उच्चतमन्यायालयेन इमरान खानस्य निगडनम् अवैधानिकम् इत्युक्तम्। अद्य इस्लामाबादस्थे उच्चन्यायालये उपस्थितः भविष्यति इमरानः। सुरक्षायै न्यायालयस्य निरीक्षणे एव स्थातुम् आदेशः। अथ अद्य IPL क्रिकेट् प्रतियोगितायां मुम्बै इण्डियन्स् दलं गुजरात टाइटन्स् दलस्य सम्मुखं स्यात्। तावत् ह्यः क्रीडिते द्वन्द्वे राजस्थान रॉयल्स् दलेन कोलकाता नाइट राइडर्स् दलम् अतीव प्रभावपूर्णरीत्या 9 स्तोभरक्षापुरस्सरं पराजितम्। अभिवादे, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमन्त्री नरेंद्र मोदी अद्य गुजरात यात्रां करिष्यति। तत्र सः गांधीनगरे अखिल भारतीय शिक्षा संघस्य अधिवेशने सम्मिलितः भविष्यति। सममेव प्रधानमन्त्री मोदी गुजरातनगरे 440 कोटिरूप्यकाणां विकासपरियोजनाः नागरिकेभ्यः उपायनीकरिष्यति। आवासयोजनान्तर्गतानां गृहाणां कुञ्चिकाः 19,000 लाभार्थिभ्यः अपि असौ तत्र समर्पयिष्यति। प्रधानमन्त्री नरेंद्र मोदी अद्य सायं देशस्य उच्च प्रविधि प्रख्यापके गांधीनगरे भविष्यति। तत्र सः स्वीय महत्वाकांक्षी परियोजनायाः प्रोजेक्ट गिफ्ट सिटी इत्येतस्याः विकासकार्याणां समीक्षाम् अपि करिष्यति। तत्र समाचरिष्यमाणे समीक्षोपवेशने चर्चा बिन्दुविषये प्रबन्धननिदेशकः तपन रे इत्येषः तावत् पूर्वमेव उक्तवान् यत् गांधीनगरं गिफ्ट सिटी इत्युपक्रमयुतं देशस्य प्रथमं नगरम् अस्ति यत्र अत्याधुनिकसौविध्यानि समाहितानि सन्ति। अतः जगतां जनेभ्यः एतन्नगरम् आकर्षणकेन्द्रत्वेन विराजते। राष्ट्रीय प्रौद्योगिकी दिवसस्य अवसरे ह्यः प्रधानमन्त्रिणा प्रविधि क्षेत्र सम्बद्धानि अनेकोपायनानि देशवासिभ्यः प्रदाय उक्तं यत् कथं हि प्रविधीनां प्रौद्योगिकीनां वा प्रयोगद्वारा साधारणं जनजीवनं सरलायितस्वरूपम् अवाप्नोति इति। तेन उक्तं यत् देशे प्रविधिप्रयोगाः नागरिकाणां प्रविधिपरशक्तिसंवर्धनार्थं क्रियमाणाः सन्ति। अथ नवसन्ततिक्रमः विज्ञाननवाचारप्रवर्धनार्थं प्रतिस्वयोगं प्रदाय देशम् उन्नतोन्नतं कर्तुमपि अभिप्रेरितः स्यात् इत्यपि तेन अत्र विशेषतः सन्दिष्टम्। दिल्ली प्रवासम् आयातः ओडिशा राज्यस्य मुख्यमन्त्री नवीन पटनायकः ह्यः प्रधानमन्त्रिणं नरेंद्र मोदिनम् अमिलत्। सः प्रधानमन्त्रिणं सम्मिल्य ओडिशा राज्योन्नतिसम्बद्धाः स्वयाचनाः पुरस्कृतवान्। यत्र श्रीजगन्नाथान्ताराष्ट्रियवायुपत्तनस्य विषये अपि एका विशिष्टा याचना सम्मिलिता अस्ति। एतस्मात् मेलनात् पश्चात् नवीन पटनायकः वार्ताहरसम्बोधनक्रमे अग्रिमवर्षस्य लोकसभा निर्वाचनसङ्गरे भाजपा इत्येतद्दलविरुद्धं विपक्षिसंयुतेः जयसम्भावनां साकल्येन निरस्तीकृतवान्।
कृतवान्। तत्र वार्ताहरसम्मेलने प्रश्नमेकम् उत्तरता तेन स्वसम्बन्धं समाश्रित्य निर्वाचनक्रमे तृतीयसंवर्गस्य सम्भावना अपि सर्वथा निराकृता। The issue of, you met Mr. Nitish Kumar yesterday. There has been, some talk about things. You have always held that the BJD will remain equidistant from both the BJP as well as the Congress. Is there any possibility of a third front? I wanted to check with you. No, not as far as I'm concerned. Not now. And what will be the position of the Biju Janata Dal then in the coming elections? You will go it alone in the Assembly and Lok Sabha elections? That has always been our principle. मोखा इत्येतत् भीषणचक्रवातस्वरूपं धत्ते। बांग्लादेश म्यामां तटवर्ती क्षेत्राणि यावत् एषः चक्रवातः प्रवर्धमानः अस्ति। ऋतुविज्ञानविभागानुसारेण श्वः प्रातः यावत् चक्रवातः एषः स्वीये साकल्यस्वरूपे स्यात् इति सञ्चेतना अपि प्रख्यापिता अस्ति। अद्य एतस्मात् कारणात् तावत् अण्डमाननिकोबारद्वीपसमूहे अतिवृष्टेः अपि आधिक्यस्य अनुमानम् अस्ति। पश्चिमबंगाले तमिलनाडुराज्ये च द केरल स्टोरी इत्याख्ये चलचित्रे प्रतिबन्धः प्रवर्तितः अस्ति। एतं प्रतिबन्धं विरुध्य अद्य उच्चतमन्यायालये प्रथमं वादश्रवणं भविष्यति। अवधेयास्पदमस्ति यत् चलचित्रनिर्माता स्वयमेव तत्र राज्ययोः प्रवर्तितस्य प्रतिबन्धादेशस्य विरुद्धं स्वयाचिकां प्रस्तुतवान् अस्ति। पाकिस्तानस्य उच्चतमन्यायालयेन इमरान खानस्य निगडनम् अवैधानिकम् इत्युक्तम्। अद्य इस्लामाबादस्थे उच्चन्यायालये इमरान खानः उपस्थितः भविष्यति। तावत् सुरक्षायै न्यायालयस्य निरीक्षणे एव स्थातुमादेशः अपि तमुद्दिश्य तत्र अस्ति। तावत् तत्रत्येन उच्चतमन्यायालयेन शहबाज शरीफ प्रशासनविरुद्धं प्रश्नाः उत्थापिताः सन्ति। प्रायः वर्षपूर्वं महाराष्ट्र राजनीतिक्रमे या ऊहापोह स्थितिः सृष्टिं गता तामेव ऊहापोहपरां स्थितिम् आश्रित्य ह्यः उच्चतमन्यायालयेन महीयान् निर्णयः एकः श्रावितः। साम्प्रतिके राज्यप्रशासने तावत् न विपरीतस्थितेः कथमपि आक्रान्तिः, परं तात्कालिकं राज्यपालं विधानसभाध्यक्षं च आलक्ष्य उच्चतमन्यायालयेन अनेके प्रश्नाः सम्मुखम् उत्थापिताः सन्ति। तावत् एतस्य न्यायालयीय विशेषश्रावणस्य अनन्तरं राज्यगतं पक्षविपक्षगतम् आरोप-प्रत्यारोप-परिदृश्यम् अनारतं सम्मुखम् आगम्यमानम् अस्ति। तावत् तात्कालिकस्य विधानसभाध्यक्षस्य सम्पूर्णभूमिकाम् आलक्ष्य उच्चतमन्यायालयेन 7 न्यायाधीशानां पीठम् एकं विरचय्य विशेषः पदक्रमः प्रदर्शितः अस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः ऐषमः षष्ठे हिन्दमहासागरसम्मेलने सहभागितां कर्तुं ढाका-नगरं प्राप्तवान्। अवधेयास्पदमस्ति यत् इंडिया फाउण्डेशन् इत्येतेन अथ बांग्लादेशस्य विदेशमन्त्रालयेन सम्मिल्य एतत् सम्मेलनम् आयोज्यमानमस्ति। अत्र सम्मेलने क्षेत्रीयसहयोगपरासु सम्भावनासु विचारः करिष्यते। हिन्दमहासागरसम्मेलनस्य विषयः तावदस्ति शान्त्यर्थं, समृद्ध्यर्थं, उज्ज्वलभविष्यार्थं च सहभागिता इति। ढाका-नगरे आयोजयिष्यमाणे अत्र सम्मेलने मॉरिशस देशस्य राष्ट्रपतिः पृथ्वीराजसिंहरूपनः, मालदीवदेशस्य उपराष्ट्रपतिः फैजल नसीमः अथ विश्वस्य अनेके नेतारः सहभागितां तत्र करिष्यन्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः ऐषमः षष्ठे हिन्दमहासागरसम्मेलने सहभागितां कर्तुं गतसायमेव ढाका-नगरं प्राप्तवान्। तत्र बांग्लादेशस्य प्रधानमन्त्रीपदासीनया शेख हसीना इत्येतया समं मेलनं कृत्वा विभिन्नेषु क्षेत्रेषु द्विपक्षीयसहयोगम् अथ पारस्परिकहितप्रकरणम् अवलम्ब्य सः तत्र चर्चां कृतवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः बांग्लादेशस्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः व्यक्तिगतम् अभिवादनं, शुभकामनाः च प्रदत्तवान्। विदेशमन्त्री उक्तवान् यत् द्वयोः देशयोः नेतॄणां मार्गदर्शनम् अथ दूरदर्शिता भारत-बांग्लादेश-मित्रताम् इतोपि सुदृढां करिष्यति। अवधेयास्पदमस्ति यत् अद्य बांग्लादेशस्य प्रधानमन्त्रीपदासीना शेख हसीना हिन्दमहासागरसम्मेलनस्य उद्घाटनं करिष्यति, यत्र विदेशमन्त्री डॉक्टर एस जयशंकरः अपि स्वीयं सम्बोधनं प्रकाशयेत्।
केन्द्रीय सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः हिमाचल प्रवासस्य स्वीये प्रथमे दिने ह्यः कांगड़ा-जनपदस्य रानीतालस्थले जनसमस्याः श्रुतवान्। अत्रान्तरे भूरिसंख्यायां जनाः भाजपा-कार्यकर्तारः च उपस्थिताः अभवन्। स्वीये सम्बोधने अनुराग सिंह ठाकुरः उक्तवान् यत् केन्द्रे मोदी-प्रशासनस्य नववर्षपूर्तिम् उपलक्ष्य एकमासात्मकं जनसम्पर्काभियानं प्रचालयिष्यते। तेन कथितं यत् प्रधानमन्त्रिणः मोदिनः नेतृत्वे प्रशासनेन प्रतिक्षेत्रं विकासकार्याणि कृतानि सन्ति। अथ कार्यकर्तारः एतानि विकासकार्याणि जनेषु प्रापयन्तु इति। 24 तो अभी 1 साल पड़ा है। अभी तो उससे पहले मोदी जी की सरकार के शानदार 9 साल पूरे हो रहे हैं। 9 सालों की पहचान सेवा, समर्पण और गरीब कल्याण। मोदी जी के नेतृत्व में जिस तरह से भारत सरकार ने काम किया है, गरीबों का उत्थान किया, तेज रफ्तार के साथ देश का विकास किया। अगर आप ये सामने लगता 4 लेन हाईवे देखेंगे, मटौर, हमीरपुर, बिलासपुर, शिमला, ये अपने आप में इस इलाके की तस्वीर बदलेगा। यहाँ से 5 किलोमीटर की दूरी पर सेंट्रल यूनिवर्सिटी देहरा, साथ में बनता जू, और उसके आगे चलता हुआ हमारा हमीरपुर से मंडी का नेशनल हाईवे 1200 करोड़ रुपए की लागत से बनता हुआ, रेलवे लाइन बनती हुई, कीरतपुर से लेके बिलासपुर नेर चौक तक का 4 लेन हाईवे, एम्स अस्पताल, पीजीआई, सेंट्रल यूनिवर्सिटी के साथ साथ हाइड्रो इंजीनियरिंग कॉलेज, IIIT, कई केंद्रीय विद्यालय, मेडिकल कॉलेज, ये अपने आप में दिखाता है कि एक लोकसभा में इतने प्रोजेक्ट ये तभी संभव हो पाया जब नरेंद्र मोदी जी की सरकार बनी। केन्द्रीय मन्त्री चलचित्रं द केरल स्टोरी इत्येतत् अवलम्ब्य प्रतिक्रियां प्रदत्तवान्। तेन कथितं यत् चलचित्रमाध्यमेन कन्याभिः अवगतं यत् तन्निकटं कीदृश्यः गतिविधयः जायमानाः सन्ति इति। पश्चिमबङ्गाले चलचित्रं नैव प्रदर्शनपरः निर्णयः यः आसीत् तद्विरुद्धमपि तेन वक्तव्यं प्रकाशितम्। वैश्विक आतंकी संगठनों ISIS की मांग पर कुछ लोग ऐसे देश में हैं जो भारत के खूबसूरत हिस्से केरला में बहुत सारे उदाहरण सामने आए, वहाँ पर लड़कियों को अपने जाल में फंसाकर जहन्नुम की ओर ले जाने का काम करते हैं, आतंकवाद का हिस्सा बनाने का काम करते हैं। और इसी बात को लेकर ये फिल्म बनी है जो लोगों को जागरूक करती है। इसमें बहुत सारी बेटियों को जानने का अवसर मिला कि उनके आसपास क्या घट रहा है। जैसे ममता बनर्जी जी ने फिल्म बैन कर दी पश्चिम बंगाल में, अब वहाँ की एक बेटी का उदाहरण कल आ गया कि उसको प्यार के जाल में फंसा के धर्मांतरण करके उसको भी हिजाब पहनाकर फिर उसको जिहाद की भाषा सुना के और उसको आतंकवादी बना के बांग्लादेश भेज दिया गया। अब अगर ऐसा देश के कोनों में हो रहा तो इन बच्चियों को धर्मांतरण से बचाने के लिए, जिहाद से बचाने के लिए, आतंकी संगठनों का हिस्सा बनाने के लिए बचाने का काम करना पड़ रहा है। अद्य IPL क्रिकेट प्रतियोगितायां मुम्बै इंडियन्स् दलं गुजरात टाइटन्स् दलस्य सम्मुखं स्यात्। एषा स्पर्धा मुम्बईस्थिते वानखेडे क्रीडाङ्गणे खेलिष्यते। गुजरातदलेन एतस्यां स्पर्धामालिकायां साम्प्रतं यावत् 11 स्पर्धाः क्रीडिताः, तत्र 8 स्पर्धासु जयः प्राप्तः। 16 समं दलं स्पर्धाशृङ्खलायां शीर्षस्थाने राजते। तावत् प्रतियोगितायां ह्यः क्रीडिते द्वन्द्वे राजस्थान रॉयल्स दलेन कोलकाता नाइट राइडर्स दलम् अतीव प्रभावपूर्णरीत्या 9 स्तोभरक्षापुरस्सरं पराजितम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। समाज की बेड़ियां तोड़कर